श्री गणेशाय धीमहि श्री गणेशाय धीमहि। वक्रतुंडाय नमः नमस्कारान् समर्पयामि। जगदम्बा स्मरणम् ऐगिरिनन्दिनि नन्दितमेदिनि विश्वविनोदिनि नन्दनुते गिरिवरविन्द्यशिरोदिनि वासिनि विष्णुविलासिनि जिष्णुनुते भगवति हेसिनि कण्ठकुटुम्बिनि भूरि कुटुम्बिनि भूरि कृते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते मय्या रम्यकपर्दिनि शैलसुते सुरवरवर्षिणि दुर्धरधर्षिणि दुर्मुखवर्षिणि हर्षरते त्रिभुवनपोषिणि शङ्करदोषिणि कल्मषमोषिणि घोषरते जगदम्बिकायै नमः नमस्कारान् समर्पयामि। श्री कृष्ण परमात्मनं ध्यानम् करारविन्देन पदारविन्दम् मुखारविन्दे विनिवेशयन्तम् वटस्य पत्रस्य पुटे श्री कृष्ण गोविंद हरे मुरारी हे नाथ नारायण वासुदेव जिह्वे बिभस्वानुदेव गोविंद दामोदर माधवेति गोविंद दामोदर माधवेति। श्री कृष्ण परमात्मने नमः नमस्कारान् समर्पयामि। सांब सदा शिवध्यानम् नमः शिवाभ्यां नमः यौवनाभ्यां परस्पराश्री नमो नमः शंकर पार्वतीभ्या नमो नमः शंकर पार्वतीभ्या। सांब सदाशिवाय नमः नमस्कारान् समर्पयामि। सूर्यनारायणं ध्यायेत् नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूति स्थितिनाशने त्रयीमयाय त्रिगुणात्मधारिणे वीरश्चिनारायण शङ्करात्मने वीरश्चिनारायण शङ्करात्मने। भूर्भुवः स्वः सूर्यनारायणाय नमः नमस्कारान् समर्पयामि। દિશાઓના રક્ષક આપણા બધાના રક્ષક એવા કાલોના કાલ ભૈરવ દાદાને પ્રણામ કરી અને આપણા આ સુંદર કાંડની શરૂઆત કરીશું। આવો કાલ ભૈરવ ભગવાનનું સ્મરણ કરી એમની અનુજ્ઞા મેળવી એમને પ્રાર્થના
करिए। ओम देवराज सेव्यमान पावनाग्निमंगलम यादयज्ञ सूत्रमिन्दु शेखरं कृपाकरं नारदादि योगी वृन्दवन्दितं दिगम्बरं काशिकापुरादिनाथ कालभैरवं भजे काशिकापुरादिनाथ कालभैरवं भजे काशिकापुरादिनाथ कालभैरवं भजे एक बार वन्दनं हजार बार वन्दनं भैरव महाराज को बार बार वन्दनं एक बार वन्दनं हजार बार वन्दनं भैरव महाराज को बार बार वन्दनं वन्दना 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 भैरव वन्दना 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 भैरव वन्दना। काल भैरवाय नमः, बटुक भैरवाय नमः, नमस्कारान् समर्पयामि। સદગુરુદેવ બજરંગદાસ બાપાના ચરણોમાં પ્રાર્થના કરીએ। સુંદરકાંડની શરૂઆતમાં બજરંગદાસ બાપાને પ્રાર્થના। ઓમ ધ્યાનમૂલં ગુરુમૂર્તિ પૂજામૂલં ગુરુપદં મંત્રમૂલં ગુરુવાક્યં मोक्षमूलं गुरुकृपा। ओम मंगल ओमकार मंगलम गुरु मंगलम गुरुपाद मंगल ओम मंगल ओंकार मंगल गुरु मंगल गुरुपाद मंगल। ओम मंगल